ओम हिरण्यगर्भः समताग्रीभूतस्य जातः पत्रिकास्दाधार्कस्मे देवाः विखा विधेयम्। आप लिखित छोड़ दो। गतिस्त्वं त्वमेका भवानी भवाब्दावपारे महादुःखभीरु पपातं प्रकामे प्रलोभे प्रमत्तः कुसंसारपाशं मन्त्रं न जानामि पूजां न चान्यासयोगं गतिस्त्वं त्वमेका भवानी न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर गतिस्त्वं त्वमेका भवानी कुकर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारणेन कुदिष्टे कुवाक्यं प्रबन्धं सदाहं गतिस्त्वं त्वमेका भवानी प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं त्वमेका भवानी विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं त्वमेका भवानी अनाथो दरारोगयुक्तो महाक्षीण दीनः सदा जामाकं ब्राह्मणाग्ं राजा ओम भूर्भुवस्वः सोमाय नमः ओम अग्निं वृदादिवः ककुत्पतिः पृथिव्याम् अयम् अपाग्ं रेताग्ं सिजिन्वते ओम भौमाय नमः ओम ओदभः ओम गंधर्वाय नमः ओम स्कंदाय नमः ओम नंदीश्वराय नमः ओम शूलाय नमः ओम महाकालाय नमः ओम दक्षादिभ्यो नमः। तो ब्रह्मलोके पृथ्वीजो श्री भागवती पीयूषपाणा रसलमे संपटदाः धान्नतोप्यायु सर्वे पृथं चेवी वैष्णवाः भृगु वसिष्ठश्च मयनश्च गौतमो मेघादिदेविलो देवरातो रामस्तथा गाधिसूतश्च शकालो मुण्डकपुत्रादिसफलपदाः योगेश्वरो व्यासपराशौ च छायासु द्वादशी मुख्याः सर्वेमपि मुनिगणाः सपुत्रशिष्याः सभिरस्वनियुक्ताः वेदान्तानि वेदाश्च मन्त्रास्तत्राशमूर्तयः तत्सप्तं पुराणानि खड्गशास्त्राणि तथा युः गङ्गाद्यासरिस्तत्रः पुष्करादिशानि च क्षेत्राणि दिशं सर्वा दण्डदेवानि च नगादयो युतस्तः देवगन्धर्वदानवः गुरुत्वाम्नाय भुगमः शम्भुचानयनं दीक्षिता नारदनेनाथ दत्तमानमुत्तमं कुमारवन्दिता सर्वे निस्ते कृष्णा तत्पराः वैष्णवा संविजक्ता न्यासिनो ब्रह्मचारिणः मुखभागे स्थितासे च तदग्रे नारदस्थितः एकभागे ऋषिगणा यत्ते दिवौकशः वेदोपनिषदो यत्र तीर्थयत्र स्त्रियोऽन्यतः जे शब्दो नमः शब्दः शंकर तथैव च शृणलाजप्रसूनां शिक्षे विषहानभूतः विमानानि समारुह्य क्रियन्तो देवनायकः कल्पवृक्षं प्रसन्नस्तान्
सर्वास्ति समाकीर्णः। श्रुतवाच एवं दिव्यचित्तेषु श्रीमद्भागवतस्य च महात्म्यमुचिरे स्पष्टं नारदाय महात्मने कुमारावचुः। अथ ते प्रणति समार्भिर्महिमा शुक्लशास्त्रव्रजः यस्य सर्वननस्य मुक्तिः यदा करतले स्थिता। सदा सेव्या श्रीमद्भागवती कथा यस्या श्रवणमात्रेण हरिचित्तं समाश्रयेतं गन्धोष्टसहस्रो द्वाशीर्षमृतः परीक्षिं संवादः शृणु भागवतं च ततं तत्संसारचक्रेऽस्मिन् भ्रमति ज्ञानतः पुमान् यावत् कर्णता नास्ति सुस्ताञ्छनं किं श्रुते बहुभिः शास्त्रे पुराणेषु ब्रवामहे एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति तथा भागति समानं नित्यं भवति यद्गृहे तद्गृहं रूपं हि वसतां च पापनाशनम् अश्वमेधसहस्राणि व्याख्यातानि च शुकशास्त्रं कथायासं याति पौरुषं तात्पानानि जीस्मिन्नः अस्मिन् तपोधना यावन्तं श्रुति सम्यक् श्रीमद्भागवतं नरेः। नो गंगा नो गयाकाशे पुष्करं च प्रयागकं शुक्रशास्त्रकथायाश्च फलेन शमनानयतः। अश्लोकार्थं श्लोकपादं वा नित्यं भगवतोद्भवं पठस्वं संकस्य नैव दीक्षिते परां गतिम्। वेदातिर्देवमाता च पौरुषसूक्तमेव च श्रीभागवतं चैव द्वादशाक्षर एव च। द्वादशात्मा प्रयागश्च कालः संवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रं च सूर्यप्रसादश्च तथा। तुलसी च वनस्तश्च पुरुषोत्तमेव च इति कान्तात्ततः प्राचीन विभागमिष्यते। यासभागवतं शास्त्रं वादमतो रश्मिनः जन्मकोटिकृतं पापं निश्चिन्ति नात्र संशयः। श्लोकार्धं श्लोकपादं वा पठेद्भागवतं च यः नित्यं पुण्यमाप्नोति राजस्वमेघयोः। उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैवं धेनु नाम सेवनं मे शमम्। अंतकाले तु येनैवं श्रुतिशुक्लशास्त्रवाक् प्रीत्यां तस्ते वैकुण्ठं गोविन्दोऽपि प्रेक्षते। हेमिषयुक्तं चिदस्नः ददाचिकसेन सह साज्यं पुलामस्ते ध्रुवं दाने किञ्चितः। आजन्मानि येन पठेन संशतः चित्तं विधाय शुकनानपीता। चाण्डालापत्संसदतेन गीतं मिथ्यासु जन्मजन्य दुःखभाजा। जिवक्षो न गोविन्दसत्त्वं यदाम पापकर्माणयः येन श्रुतं सुखदवाचनं किञ्च तेनां कर्तुं विष्णुदेवीर्मस्वः। पण्ये च लभ्यते तेन योगनिधि श्रीमन् सुतव्याप्रयत्नतः। दिनानां यतो नास्ति श्रद्धा श्रवणं मतम् सत्येन ब्रह्मचर्येण सर्वदा श्रवणा वयम्। अस्वस्थकालो बोधोऽयं वीरसं शुक्राज्ञा मनोवृत्तिजश्चैव निमाचनं मे तथा। दीक्षाकृति सख्यातां सप्ताहश्रवणं मतं सदान्तं श्रवणे नित्यं माघीदावाद्यदफलं। तत्फलं सुखदेवेन सप्ताहे श्रवणे कथं चिदानशक्यादिघातः इति चेवाश्रयात् कलिडदोषं बहुताश्च सप्ताहश्रवणं मतं। यत् फलं नास्ति तपसा न योगेन समाधिना अनाशेन तत्सर्वं सप्ताहश्रवेण लभेत्। यदा गर्जतिं सप्ताहो गर्जति वृदात् तपसो गर्जन्ति प्रोक्षिन्नः नित्यं चेहि गर्जति। योगाजगतं सप्ताहो ध्यानाञ्जाचे गर्जति किं ब्रह्मो गर्जनो कस्य रे। ये गर्जति
शौनकवाच शास्त्रीं कथं कथानकं ज्ञादिनाथ विनिगणिंशां प्रातं निःशेषे भागवतं पुराणं जातं ततो योगविदादिसूचकं श्रुतवाच यदा कृष्णोद्धरात् कृत्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्याप्यो निर्विवाक्यं ब्रवीत यदभोवाच त्वं तु यस्यामि गोविन्द भक्तकारि विधाय च मञ्चित्यतेनं चित्त्वां तुं श्रुत्वा सुखमावह आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः खलाः तसंगेन मनसां तोऽपि गमिष्यद्युगते यदा यदा भागवती भूमिर भूमरूपेण कमाश्रितम् अन्यो च दृश्यते प्रातः तं मे कमललोचनम् अतः सत्सूर्याकृत्वा भद्रस्य मे व्रजं भक्तार्थं जातो निराकारो चिन्मयः तद्योगेन ते भक्ता कथं सिद्धि भूतले निरोगेन पासने कष्टं मतः किञ्चिद्विचारयः इत्युक्तं च श्रुत्वा प्रभासे चिन्तनद्वरेः भक्तावलम्ब्यानार्थायां किं विधेयमेति च स्वकीयं यद्विजस्वं यथा भागवते तथा तिरोधायं प्रविष्टोऽयं श्रीमद्भागवतवर्णनामम् तेनेयं राङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः शिवनाक्षिं भवात् पाठां दृशापापणासनि सप्ताश्रवणमतेनं सविढ्यो दिमे कृतं साधनानि तिरस्कृत्य खलु धर्मोपेमितः दुःखदारिद्र्यं दुर्भाग्यं पापाक्षेत्रलकाय च तां क्रोधजतार्थं हि खलु धर्मो विदितः अन्यथा वैष्णवी माया देवीपि कृतिर्जदाः कथां त्यक्त्वा सवेदमुग्रः सप्तानुप्रकृतः श्रुतवाच युन्नगास्त्रिधर्मे च व्यासादिशि विषभायाम् अस्मिमेकं समुद्रवाणिम् इत्येषनं सौनत्वं भक्तिसुप्तं तौ तरुणो इदां मेनि गृहीत्वां प्रवेकरूपं क्षमा सहसा इदानीं विरासितं श्रीकृष्ण गोविन्द हरे मुरारे नमथेति नामानि महोरवन्ति तां जगतां भगवतार्थभूषां सुचारुगीशां सदस्याः कथं प्रविष्टा कथमागतेयं मध्ये निरामिति तटयन्तः उच्चो कुमारा वचनं तदानीं कथारगर्तो निष्पति धुनीयम् एवं गिरशा ससुता निशम्य सनत्कुमारं निविजाद सम्रा भवेत् दिव्यं कृतस्य पुष्टा कलीपुनस्तमपि कथारसेनः वाहं तिष्ठाम्योधना ब्रवन्तो ब्रह्मा इदं ताद्गिरिमुचीरिति भक्तेषु गोविन्दस्वरूपि कत्रे हेमदत्री भवरोहन्ति शातं तिष्ठश्रीन स्तर्याणां नियन्दवैषणमपानशानि ततोऽपि दोषा कलिदायिमे त्वा दुष्टो न गता प्रवेपि लोके एवं तदावसरेणपि प्रमत्तः श्रद्धां निष्पन्ना हरिसवचित्ते सकलभुवनसमन्विदाति धन्या निवसति हृदि तेषां नियुक्तः हरिरपि निजलोक सर्वदां इदानीं सर्वगतोऽपि मां प्रहसत्तं सविशुद्ध्वः इदानां जीभवः ब्रह्मानकस्यं भुवि भवत्वः भवता नभस्सन्तस्तानमुक्ता श्रीतपेन कृष्णसमादमन्ये इदानभक्तान् सद्भावः इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये भक्ति निर्वाण प्रध्याय हरि ओम वृंदावन बिहारी लाल की जय। श्रुतवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमौलिकं नीजलोकं प्रीतज्य भगवान् भक्तवत्सलः वर्णमाली घनश्यामः वेदवासा मनोहरं काञ्चनकलाप्रचुरो लसत्कुटुमण्डलः निसङ्गकौस्तुभिर्विराजितः
कोटिमन्तमामन्युः हरिचन्दने चर्चितः परमानन्दचिन्मूर्तिधरो अधरो न मुरलीधरः आविवेशं स्वभक्तानां हृदयानमलानि च वैकुण्ठवासिनो ये च वैष्णवा उदभवादयः तत्कथा श्रवणार्थं ते ऊढरूपेण संस्थिता तदा जय जयालाभो रसपुष्टि विलौकिके चूर्णम् अश्वत्थामुष्टः मुसलेन उद्भूतः तत्सभार संसितानां देहिके हात विस्मृतः दृष्ट्वा च तन्नमाश्चं नादवाक्यं ब्रवीत अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्यो विलोकितो मा मूढां सता पशुपक्षिणोऽत्र सर्वेऽपि निष्पापात् भवन् अतु निर्तिननु तस्ति न किञ्चिणः चित्तस्य शोधाय कलो पवित्रम् अघोगविध्वंसकरं तथैव तथा समानं भुवि नास्ति चान्यत् केन विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः ये मानवः पपतु सर्वदा सदा दुराचरता विमन्नगणाः क्रोधाग्निदग्धा कुटिलास्तकामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पिपीत्तादृशाः सकृतिस्वाकुलसारधर्मवर्जिताः ये दम्भिका मर्जिनोपहिंसिकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चगोपाच्छलकत्नाकरिणः क्रूडापिशाचाय विदित्वाणयादस् ब्रह्मपुष्टाभिवृत्तिकारिणः सप्ताहयज्ञेन कलौ पुनन्ति कायेन वाचा मनपीनपातकं नित्यं कृतं सदा हठेनियः परभ्रष्टां मलिनादुराशयः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते करिष्यामः इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिना प्रदायते तुङ्गभद्रातटे पूर्वं भूतात्मनमुत्तमं यत् वर्णास्तवधर्मेण शतशतकर्मा परस्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो विधिभास्करः भिक्षुको वित्तवान् तत्प्रिया सुन्दरी स्मृताः स्ववाक्यं स्थापिता नित्यं सुन्दरी शुक्लोद्भवा लोकवार्तार्ता क्रूरा प्रायशु बहुजल्पिका सुराचुगृहकीर्तिषु विप्राणकलप्रियाः एवं निष्पत्तु प्रेम्णा दम्पत्योरवमानयोः अर्थाकामस्तीर्यश्मन् इदानीं सुखाकृतादिकं पंसगर्माशवादब्दः इदानीं सन्तु हेतवे गोबुहेन वंसांसि दीनेऽपि अक्षतमे सदा यदा धनार्थं धर्मगारवेणं तव्यानीतं तथापि च पुत्रो यदा वा पुत्रिः न स्यान्नैभृशम् एकदा सौद्युदुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातः तदागं सुपुरोगिवानं पीत्वा जलं निष्पन्तस्तः प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कृतमागतः दृष्ट्वा पीतजलं तु विप्लुयास्तवन्दिकं नत्वा पादस्य निस्वनम् इदानीं संसितं पुरः पितरुच्चाय यदा भावः भवतस्वेदि प्रमुखः कथं रोदसे विप्रं त्वं का ते चिन्ता बलीयसे वदत्वं सत्वरमह्यं स्वस्य दुःखस्य कारणं ब्रह्मणवाच किं प्रविरमृषि दुःखं प्रपापेन सञ्चितं मदया पूर्वजानस्तोऽयं कवोष्णं मुन्भुञ्जते महदत्तम् एवं गृहन्ते प्रीत्या देवादुजातयः प्रजा दुःखेन शून्योऽहं दस्ताने हि गतः नीतं प्रजाहीनं
दिजीवं च प्रजाविना दिग्धनं चानपत्यस्य दिग्नं सन्तति विनाहं पालयन्ते यथा मया धेनुभक्षिता सर्वथा भवेत् यो मया रूपितो वृक्षः सोऽपि बन्धस्तश्रीतं यत् फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भासपतस्य किमतो यदा जीवेत मीना इति उक्त्वा सोरुचिर ओचासमे दुःखप्रीतः तदा तस्संशिदा भक्ते गणाभूतगरीयसे तदा क्षमालाभनस्त्यं योगवै भवान् सर्वज्ञात्वा जाति पश्यं विश्वदेशं विस्तरं यतिर्वाच मुञ्जज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु क्षमासाध्यं तद्विजेशमावसानं शरणो विप्राह मया परं प्रारब्धते ये को लोकितं सप्तजन्मवधि तव पुत्रो नैव च सन्तते सगरो दुःखं पामं पुरा तथा श्रीकृष्णकुटुम्बस्वः सन्न्यासर्वदा सुखं ब्राह्मणवाच विवेन भवद्देवः पुत्रदेहि बलादपि नो चान्यं प्रातस्वः सोऽन्ति मे मूर्छितः पुत्रादिष्टं सुखहीनोऽयं सन्न्याससुखेभिः गिरस्तं सरसो लोके पुत्रप्रेमृत्तिकाम् इति विप्रान् दृष्ट्वां ब्रवीतं मे तपोधनः चित्रकेतुर्गता कष्टः वेदान्तिर्मागतः नो यास्यामि सुखं पुत्रा अद्यता देवहेतुत्तमः अतो हठेन युक्तोऽसि अत्रं कीपदाम्यहं तस्माग्रहं समालोक्यं फलमेषे दत्तवान् इदं भक्ष्यं प्रत्यात्वं तथा पुत्रो भविष्यति सत्यं सोऽहं दया दानम् एकं भक्तं तु भोजनं प्रसावधि स्त्रियां कार्यं तेन पुत्रोऽति निर्मलः एवमुक्त्वा योगी विस्पृष्टो गृहमागतः कल्या प्राणो फलं दत्त्वा स्वीयस्तु पुत्रचितो तरुणी कुटिला तस्य महाक्षसेने क्रोधम् अहो चिन्तामुत्पन्ना फलं चाहं च भक्षये फलभक्षेन गर्भस्वादम् इदानीमिद्वयः स्वल्पभक्षं सशक्तिः एका कथं भवेत् दीर्घाटु ब्रजवादं फलानां दीर्घतं शुक्रवन्ति शुनावृक्षे कथमानविसृजेतं स्तेन गस्तासः प्रवस्तदातो मरणं भवेत् प्रसूतोदाहरणं दुःखं सुकुमारी कथं स्नेहि मुन्दयामयि सर्वस्वं नान्दामि तदा शेषोचाननिमो द्राध्या दृश्यते लालने पालने दुःखः प्रसूत्या संवर्तते वन्ध्यवा वा विधवा नारी सुखनी चेति मे मतिः एवं कृतज्ञयोगेन तत्फलं चेय भक्षितम् उत्यापृष्टं फलं मुक्तं मुक्तं चेत्युत्तरम् एकदा भगिनी तस्यात् अस्य गृहं श्रीक्षिगतां तदग्रे कथं सर्वं चिन्तेन महतिः समे दुर्बला तेन दुःखेन हानुजे कर्माणि किं सा प्रविन्नगर्भोऽस्तनीतुं तास्यामि प्रसूतितः तावत्कालं सगर्भेणं कृत्वा तिष्ठन् सुखं पित्तं च मे संसः नास्ति बालकं खानमाशिको मृत्यु बालिति लोको भविष्यति तद्बालं बोधिष्यामि नितमागत्य गृहे गृहे फलं वाप्यतं यत्सः धेनिष्पृच्छेद साम्प्रतं तदचरितं सर्वं तदेस्ति न भावतः अतकालेन सा नारी प्रसूता बालकं तदा आनीयं जनको बालं रस्य दुन्दनी दधौ तया चोक्तं भद्रे परशुतं सुखवर्षुकं लोकस्य सुखस्तेतं ते प्रचोदयातं ततो दानं द्विजातेभ्यो जातकर्म विधाय च गोत्रवादिश्च भवतः द्वारे मङ्गलं बहु तद्दैववाक्यं सन्त्यं नास्ति कुचे मम अन्नस्तेन निर्धया कथम् इदानीं बालकं
मृदगसमृतप्रसुताया मृतो बालस्तु वर्तते ताम कार्यं गृहे रक्षसा दीर्भिः पोषिष्यति पतीनां तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य दण्डकारिति नाम मात्रां प्रतिष्ठितं त्रिमासे निगते चात्र साधेनु सर्वेभर्गं श्रवां सुन्दरं दिव्यं निर्मलं दानी कनकप्रभा दृष्ट्वा प्रसन्नो विपूतं संचकार श्रीमादधे मृत्वा सर्यच्छना सर्वे विद्वाशमनागताः भाग्योदयो धुना जातो आत्मदेवस्य पश्यतो हिण्मबालप्रसूतस्तु देवरूपीति कौतुकम् नो ज्ञातं तद्रश्यतं केनापि विधियो गतः गोकर्णं तु सूतः सृष्ट्वा गोकर्णं चापचाकरोतं क्रियाकालेन तो जातो तरुणोत्तनयावुभवो गोकर्ण पंडितो ज्ञानी दुर्दकारी महाखलः स्नान शौच क्रियाहीनो दुर्भक्षी भविष्यतः दुष्विगता सप्तस्तेनं ज्ञानं भोजनं चौरं सर्वज्ञदेशे परमेश्वरे प्रदीपकः ललायान करगन्धर्वां यस्सानिधीन कुपिण्यतः हिंसकः शस्त्रधारितो दीनान्धा प्रपीडकः चाण्डालभृतो नित्यं पाशस्थं शवस्सगतः तेन विश्याकुङ्केनं पितृवित्तं च नासितम् एकदा पितृताडय पात्राणि श्रीमाहतरम् तत्पिता कृपणः प्रोच्ये नरोधम् बन्धवासमाचीनं तो दुःखदायकः तव ज्ञानं गमिष्यामि दुःखं मे व्यपोहिते प्राणस्तान् दुःखेनाम् अहं संसितं इदानीं तु समागतं गोकर्णो ज्ञानवंशितम् इदानीं भवतः ज्ञानः बोधमासं विरागणः असारः खलु संसारो दुःखरूपी मोहकः सुतः कश्यं धनं कस्यं जानीयनिमिषमः या भवतः प्रामुखानः सत्यानां जीवन्तकः नो चन्द्रस्य किञ्चित् इदानीं विद्यतः सुखमस्ति विरक्तस्य मुखेनान्तजीविनः मुञ्चज्ञानं प्रजारूपं मुहूर्तं नरके गतिः निष्पत्तिदिहों सर्वं त्यक्त्वावनवज्रः त्यक्त्वां प्रियत्वः भवतानि प्रमुखः अन्धकूपी यदा भवतः प्रखामजीजस्वजरे भवतां प्रमुखाय स्वा इदानीं दयानिधि तं भवतः प्रमुखाय स्मः देवस्त्रीणि प्रमुखयः इदानीं सुन्दरं च इदं सुदयानिधि गोकर्णवाच देहि संस्थमारुधिरोमि यज्जतो न तयास्तं विमानः पश्यानिशं जगदशन्नपुष्टः इदानीं भवति भवितिष्ठः धर्मभस्वं सतत्यजः लोकधर्मान् सेवस्य जातः इदानीं भवतः प्रमुखाजस्यः सेवानितरात्मतत्त्वम् भवतं प्रमुखाजस्मिन् कृतानां भवति प्रमुखः श्रुतवाच प्रियोपासते तेनं जननी मे त्रिदिता इदानीं भवतः प्रमुखस्य तिष्ठति न कीर्तयः इदानीं भवतः सस्वाक्यं पुत्र मे दुःखः भवतं प्राणमुख्यः से इदानीं जीयतः कुपीपातः कुतो रात्रो तेनिशा निधनं गता गोकर्णस्ततानः वियोगनामि संसितं न दुःखं नो सुखं तस्य नो वैरी नापि बान्धवः निन्दकारिकृते दृष्टः पञ्चनिवे भूतयः अत्युत्तरं कृता तस्वः इदानीं शुभोगणः एकदा कुटलस्तास्तु भूषाण्यनिवेशवः तदर्थं निर्गतो नानं वित्तशेन पुण्गतः तभ्यो सरस्त्राणि भूषणानि गृह्णति यः भवतां प्रमुखं यस्यः विश्वानि चायनः यथा नित्यमपूजातः विकार्यं भविष्यति वित्तं हत्वा पुनश्चैन मारिष्यन्ति निश्चितं
अतोतरं गुप्तैग्रमं मशबाभिहन्यते निहन्न निहता यस्मन्न भवताः इति निश्चं कृत्वा भवान्ति पाषण्णकण्ठे निधारस्यः तस्मन्वचक्रमाणं कर्मुः त्वरितं च चित्वा नस्त्वानमे भवन् तस्यानुसङ्गात् सन्तन्मुखे विचिन्नक्षिक्षपः अग्निज्वलाति दुःखेन व्याकुलो निधनं गतः तनदेन मुञ्चगते प्रायः साशिकास्त्रियः न ज्ञातं तदृश्यं तु केनापिदं तथैव च लोके पृष्टा वदन्ति स्म दूरं यातः प्रियो हिनः आदिमिष्यति वर्षे यस्मिन् वित्तलोभान् विकर्षितः स्त्रीणां मे विश्वासं दुष्टानां कार्ये बुधः विश्वासे च स्थितो मूढः स दुःखे परिभूयते क्षुधाम्यं वचो यासां कामिनां रसवर्धनं हृदयं स्वराधाप्रियः को नाम्ये योषितां सहजं वित्तं वाताता उल्टा भोर्भर्त्रिका दुन्दकारी बभुवाथं महान् प्रेतः कुकर्मतः वात्यारूपधरो नित्यं धानसादिशोदुतरं शीतात् परिपुष्टं निराहार विपाशितः न लेभे शरणं कोऽपि देवेति मुद्वणं नित्यान् गोकर्णो नित्यं लोकाद्भूयतः अनाथं तो वेत्तमेवं त्वया श्राद्धं चिन्कृतं यस्मिन् तीर्थे तु संयान्ति श्राद्धं भवरत्तिनः एवं भ्रमन् स गोकर्णः स्वपरं सवेयनिदितं रात्रौ गृहाङ्गने शक्तं मागतो लिखितः परे स गत्सं विज्ञाय दुन्दकारी स्वभावतः निशीथे दर्शयामासं महारुद्रं वपुः यस्मेनं स्कृदन्ते सुकृञ्च महेशो भवत् सकद्वं सकृचाग्नि ऊनसंप्रशो भवत् वेमित्वं वेदभक्तः विदाने संयुतः अयं दुर्गतिं कोऽपि सापन्त्रभितं गोकर्णवाच कस्तरोत्रडात्रो पूतो यथाधार्यो धरामिमां कि वा प्रेतः पिशाचो वा राक्षसीं सञ्चणः सूतवाच एवं पुष्टस्तदादेदं रुच्यदीने पुनः पुनः अशक्तो न वञ्चनारे सामात्रं चकारः ततोज्ज्वलो न जलं कृत्वा गोकर्णं मुदिरेयतं तत्सेहन पापोषिं प्रमत्तो न क्रमेण प्रीतवाच अहं भ्राता तद्योषिमि दुन्दकारिति नामतः स्वकिनेवं द्रोषेणं यत्त्वं नासितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं चतुर्वेणे मारितः अतः प्रेतस्त्रिमान्नो दुष्टा च महाम्यहं वाताहारेण जीवामि देवादिनोत्पलाम् अहो बन्धो कृपासिन्धो भ्रातमामा सुमोचयं गोकर्णो वचनं श्रुत्वा तस्माकं ब्रवीतो गोकर्णवाच तदर्थं तुं भवतः यस्मानि विविधयतः निदानं सदस्वरूपः यस्मिन् निधीयते ततः सुप्तं विज्ञानाय दुन्दकारीशबान्धव निशीथे दर्शयामास महारुद्रं वपुः असनेशं सुसङ्कृशः महिषो भवत सगतं सुल्ताग्निः पूर्णसं च पशोऽभवत् प्रेतमिदं दृष्ट्वा गोकर्णो संवितं गतम् अयं दुर्गते कोऽपि निश्चितायत्रमृतं गोकर्णवाच तस्वग्रो रात्रो कृतो यातो दशामिमां किं प्रापेत पिशाचो वादचुषिषण्णः सञ्चनः सूतवाच एवं ध्यानवत्तः यस्मानि भवत्प्रः यस्मिन् देहे ज्ञातं भवतानि प्रमुखः यस्मिन् देवते भुवः यस्मान्मनिधीयते स्नानं भक्तेन भवतः यस्यानां भवतः प्रमुखः
यस्मिन् देहं यमनः भवतानां प्रमुखं यस्मिन् देहे भवतः स्वां यस्मिन् दीयते। सूतवाच एवं पुष्टददातेन रुच्यते चे पुनः पुनः असक्तो वचनं संसनं सज्ञामात्रं चकारशः। ततुज्ज्वलो जलं कृत्वा गोकर्णस्तमे यतः ततसेहत पापोषो प्रवक्तुमुचक्रमे। प्रीतवाच अहं भ्राता तद्यमस्मि धुन्धकारिति नामतः स्वकिनेव दोषेण भ्रमत्वं नासितं मे मया। कर्मणो नास्ति संख्यामि महाज्ञाने विवर्तिनः लोकानां हिंसकः सूत्रीं स्त्रीभूत्वेन मारितः। अतः प्रेषत्वभावतः यतानि महाम्यहं वातावरणेन दृष्ट्वा वदामि वदाम्यहम्। अहो बन्धो कृपा सिन्धो व्रतं मे सम्मोचयं गोकर्णो वचनं श्रुत्वा तस्य वाक्यं ब्रवीतं। पूर्णवाच तदर्थं तु गया पिण्डो मया दत्तो विधानतः तत्कथं चैव मुक्तोऽस्मि अपारस्तरमिदं महत्। प्रयासराधान्नमुक्तिहेतिस् उपायो नाम शिविन्नः किं विधेयं मया प्रीतं रसप्रवादसंविस्तरः। प्रीतवाच प्रयासराद्धं तमेव प्रेम। व्यासवाच इति सम्प्रश्नो सहिष्ठो विप्राणां सुमहर्षिणिः प्रतिपूज्यं रसेशं युक्ते मित्रमिः। सूतवाच प्रतिपूज्यं वचस्तेषाः प्रवक्ते विचिक्रमे। सूतवाच यः प्रवचन्तमेतत्कृतत्वः व्यापनिर्गतार आजुहाव पुत्रेति तन्मता त्रस्नेदः अस्तं सर्वहृदे मृषमास्मि। यः स्वभान विपलास्तन्नमेकं मध्यापितान शान्तितोधनं संसारिणां कुर्णान् पुराङ्गनः तपस्यान् गुरुपुनीनां नारायणं नमस्कृत्य नरं चैव नरमुत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत। मुन्यः साधु पृष्टोऽहं भवदिलभोदनमङ्गलं यत्कृतः कृष्णसंप्रश्नो येनात्मस्मृतितः। सौमे पुंसां परो धर्मो यतो भक्तिर्क्षणे अहेतत्प्रतिहिता यथा आतं प्रसिद्धतिः। वासुदेवो भगवती भक्तियोगः प्रयो निजं जनत्यासु वैराग्यं ज्ञानं चोद्यते हेतुकम्। धनमः स्थितं पुंसां विस्मीनं कथासुजः नोतप्यादेतरतिं सर्वं ज्ञानेभिः केवलं। धर्मस्य तथा वर्गस्य नार्थोन्नतोपकल्पयते नार्थस्य यदा भवतः लाभाय तस्मृतः। कामस्य दीनः श्रीवीर्यान् भावतः प्रमुखं मनज्ञातः संस्कृतां नेत्रवः। वदन्ति यस्मिन् देहः यजमान्य व्यक्तिन शब्दः गिरानं भवतः प्रमुखा यस्मिन् देयानं दृश्यते। तदन्मामुनयो ज्ञानं वैराग्येण युक्तया पश्यन्ति चापात्मानः भक्ता शृणुतेया। अतः वृन्दे श्रेष्ठा भरमा शरणान् भागशः अस्तां धर्मस्यानां सिद्धिनेमीशनम्। तस्मादेन मनसा भगवन् सत्त्वानि पतिः श्रोतव्यकृतस्य पुण्यस्य नित्यता। धनुष्युक्ता कर्मविन्धानां विदानां शिवनिविदिष्टतः इदां भवतव्यकृत्यामपि स्वस्तिने वीणनात् शृणुतमानजस्वः भावानि प्रमुखः यस्मिन् देहे ज्ञातभावं भक्यता नैशक्यतः। इदानां सुश्रवो सद्यः वासुदेकं कथारुचिः स्याः महोत्सेव्या विप्रा पुण्यतीर्थानि सेवनात्। शृणुतमा स्वकथा कृष्णः पुण्यशर्वन्मे कृतनः हद्यन्तस्थो भवद्भद्राणि विधोनोति सुसतां। नष्टप्रायेण प्रादेशु नित्यं भगवत् सेवया भगते शोकेनं भक्तिर्भवति श्रेष्ठतम्।
इदं तदा स्वभावः कामविश्वनिधाम् इदं सन्तते प्रसिद्धति निदानसे भक्तियोगतः भगवता निज्ञानं मुक्तसङ्गस्य जायते विद्यते हृदयग्रन्थिस्यन्ति सर्वसंशयाः चियन्ति चासकर्माणि दृष्टिवाणीश्वरे अतो ते कवचो नित्यं भक्तिमेयशुदेवतः दानं भक्तिश्रीगुभ्यः यथा ज्ञानानञ्चतः सर्वदानं प्रसिद्धतः यस्मिन् दानं देहि चित्रमम् सत्तमरस्त्वं विधि प्रकानस्तः युक्तं परपुरुषं विह्यासधत्ते क्षित्वानस्य सतमसज्ञाः श्रेयसत्रं स्थानश्वः पार्थिवीधरणीश्वस्तहं दाग्निस्नमयः ततस्तु सस्त्वसत्त्वम् इदानीं मे दर्शनं भोजिनी मुनिस्त्राग्नि वक्ष्यन्तु वीक्षयं सत्विशुद्धं क्षेमाय कल्पन्ते नितानिह मुमुक्षो घोररूपान् हित्वा भूतपतिनथ नारायणकलाशान्ता भजन्ति हनसूयवः यस्त्रवं प्रकृतयः शमलीलाः भजन्ति वे पितृभूतप्रजितादीनं स्नेप्रियसुप्रवः वासुदेव परावीरा वासुदेव परामखाः वासुदेवं परायोगा वासुदेवं पराक्रियाः वासुदेव परं ज्ञानं वासुदेवं परं तपः वासुदेव परो धर्मो वासुदेव परागतिः सेवेदं देवती गणनादिषु श्रीमद्भागवती महापुराणे परमहंस्यां श्रीकान्तकुन्दे हिमाख्यानुध्याय हरि ओम तत्सबलि वृंदावन बिहारी लाल की जय। श्रुतवाच जगृहे पौरुषं रूपं भगवान् महदादिवि सम्भूतं कोटस्कलमादो लोकसी शिक्षया यस्माभशिष्याणस्य योगनिन्द्राङ्कितन्वतः नाभिहुवादवजात्साग्द्विपरमा विश्वं प्रजापतिः यस्मान् संस्थाने कल्पितो लोकविस्तरः तदेव भगवतो रूपं शुद्धं सत्त्वमूर्जितम् पश्यन्नन्दोरुपतश्चक्षुषाः सहस्रपादो भुजानादभुतं सहस्रमूर्धसर्वनाचिनासिकं सहस्रमूल्याम्बरकुण्डलोत्तमस्तम् ईत्रवतारणामं निधानबीजमव्ययं यस्याशांसेन सिद्ध्यन्ति तीर्तिहडनलादयः शै प्रथमं देवः कौमारं सर्गमस्थितम् चचार दुश्चरं ब्रह्मा ब्रह्माचरमखण्डितं पीतं च भवायाश रसातलगतां मही उदवसितनुपादत्त यज्ञे ससोत्रं वपुः तृतीये विशिग्रसज देवसित्वं मुपेत्यसः तत्र सात्वामाचश्चैर्यं निशकर्मं कर्मणां जतः त्रिये दत्तकर्मशाला धर्मलगासंगे नारायणां मे प्रीतिः भूत्वा पपेशपेतमकदं करो दुश्चरं मे तपः पंचमः कपिलो नाम सिद्धेशकालविलुप्तं प्रोवाचार सूर्ये साक्ष्यं तद्गामिनीर्नकम् खष्टे अत्रैरपतत्वं वृतः प्राप्तो न जुनसया आविच्छिन्नतिमलकार्यं प्रह्लादवीक्ष्यं उचिबाण ततः सप्तम् आकृत्या रुचितज्ञो भवत्तदातयः स यथाधं सुरगणैरपाद्यं शम्भुः वात्रम् अष्टमे मेरुदिव्यातो नाभिर्जातोरुक्रमः दर्शयन्वत समुधिराणां सर्वाश्रवणस्य कृतम् श्रीश्रीर्भियाचित्तुभेजे नवं पातिवपुः दुग्धमादेशविरेशनं विप्रास्तिनिशोस्तमः रूपं सौसगृहे मदस्य
साक्षु शोधति संपल्लवे नाभ्याराग्येन महिमामप्पं तिष्ठतः मे मनुम तुषारुगारुदग्धे मृथा मन्दराचल दग्धेकमठरूपेण प्रीतिकादशे विभुः धान्वन्तरं द्वादशं त्रयोदशमेव च उपायदस्वान्मोहिना मयस्थितया चतुर्दशं नारसिंहं द्वितीयेन मूर्तितं ददार करजे वक्ष यस्करां कर्तृक्षताः पंचदशं वामनकं कृत्वा गार्धरं बलेः पदत्रयं याचमानः प्रत्यादिशस्त्रीशिविष्टपम् अवतारे षोडशमे पश्चिम ब्रह्मण्डो नृपान् त्रिसप्तकृतं कुपितो ईशानकरो महिमा अतः सप्तशी जातः सत्यवत्या पराशरात् चक्रे वेदतरुशाखां दृष्ट्वा पुंसो मेघसः नरदेववात्मनः सुरकारितकृष्णया समुद्रग्निग्रहादीनि शक्तिविज्ञानपरम् एकोनविंशे विंशतिमे वृषणेपे जन्मनि रामकृष्णाविति भोगो भगवान् ततः कलौ संवृत्ते समूहासदृशां वृद्धो नाम सूतः वित्तेषु भविष्यति अथासो युगसन्ध्या देशप्रयागेषु ददशाजसु जनिता विष्णुयशो नामना कुलते मे ततः अवताराः संख्येनं हरेशत्वनिधिद्विजा यथा विदासिनः कुल्या सरसस्सु सहस्रशः श्रेयो मानवो देवा मनुपुत्रा महोत्तिजसः कला सर्वे हरिदेवं सम्प्रजातस्तथाम् इति सकलसम्पुंसं कृतस्तु भगवान् स्वयं इन्द्राणि व्याकुलं लोकं मिडन्ति युगे युगे जन्मगुह्यं भगवतो ये एतत्प्रेतो नरः सायं प्राप्त निर्णयं भक्त्या दुग्रामिति मुच्यते एकदुतं भगवतो अपश्यं नानित्रितात्मनः मायार्गुणिर्विचरितं मदाभिरात्मनि यथा नभसि मे घोर्यो ऋणवा प्राथितनिने एवं दृष्टता दृश्यवारो हितं वद्मुद्भिः अतः परं यद्वक्तं व्यूढं गुणव्यूहितम् अधिष्ठान श्रुतवस्तुभ्यः वासं जीवो यत्प्रणवः यत्प्रेमे शब्दुपे तद्वेन सन्धिष्ठिताः अभिहांसामात्मनि कृते इति स्वीमे दर्शनम् देवी मया वेशाद्वितिः सम्पन्ने वेदेन महीयते एवं जन्मानि कर्माणि यस्येन मे चण्यतः वरिष्ठन्त्यस्य कवयो वेदगुणानि हप्तवैः सदेन विनिस्वानमूलीलः तन्ते सन्तति यस्मिन् भूतेषु चान्तर्यात्मक आडान् विगते खड्गुणेषु नो चासङ्कृतं धातुः रवेति जन्तुकुमनीषुभिः नामानि रूपाणि मनोवचोभिः सन्तवन्तो नटचर्याभिविज्ञाय सवेदधातु पदवीपरस्य दुरन्तवीर्यस्य रथाङ्गपाणे योगमायां सत्ययानुवृत्तया भजेत तत्पादसरोजगन्धम् अतेः धन्या भगवन्त इत्थं युद्धासुदेवखिलोकनाथे कुर्वन्ति सर्वात्मकात्मभावं न यत्र भूयः परिवर्तनुग्रह इदं भागवतं नाम पुराणं ब्रह्मसमन्वितम् उत्तमश्लोकचरितं चकारभर्माम्बिके श्री श्री साई लोकस्य धनमस्वत्तनं महत हृदं ग्राहस्यामासं श्रुतमात्मताम्बरं शर्वेदेहितामासानं सारं सारं समुद्धृतं चतुस्रवावर्यामास महाराजां परीक्षितं रायोवश्चं गङ्गायां परितं पारशर्भिः कृष्णे स्वधामोद्गते ध्रुवज्ञानादिविशः कलो नष्टदिशामीश पुराणोपगुणोदितः
ततः क्रियतो विप्रा विप्रेषि भूतेजसः अहं चाद्यन्तं निविष्टः यत्यानां मे गृहात् सोऽहं सर्वनिष्यामि पितादिति यथामिति। श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां पुण्यस्कन्धे नवम्याख्यान वृंदावन विहारी लाल की जय। व्यासवाचम् इति प्रमाणं संपूय मुनिनां सन्नितानां यस्मिन् देवस्य विप्रायः यस्मिन् दुःखं प्रवृतः देवस्य भवता प्रमुखः यदानि कृतानि प्रमुखा यस्मः यथा भक्त प्रमुखा न देहि यस्मिन् शतं भवाचः शौनकवाच सूत सूत महाभाग वदनो वदनाम्बर कथां भागवती पुण्यां यथा भगवान् शुकः कस्मिन् युगे प्रवृत्ते अस्थाने वा केन हेतुना कुतः संशोधितः कृष्णः कृतवान् संहितां मुनिः तस्य पुत्रो महायोगी समुद्रे निर्विकल्पकः एकान्तमतिरुद्रो गूढो मूढुर्गीयते दुष्टा बाणयान्तमुष्टा जातमेमि जन्मगणं दिव्यो हृया परिदुर्धनः सूतस्य चित्रं तदिच्छं प्रजन्ति मोनो जगत्तवस्ति स्त्रीपुदातस्य विचिद्रष्टः कथमालाक्षितं प्रोरेत् साम्प्रतको जञ्जालनाम् उन्मात्तज्वनभातः ईशाने मे मा ददे